अथ श्रीललितासहस्रनामस्तोत्रफलस्तुतिः इत्येतन्नाम साहस्रं कथितं ते घटोद्भव रहस्यानां रहस्यं च ललिता प्रीतिदायकम् सर्वापमृत्युशमनं कालमृत्युनिवारणं सर्वज्वरातिशमनं दीर्घायुष्यप्रदायकम् अनेन सदृशं स्तोत्रं न भूतं न भविष्यति सर्वरोगप्रशमनं सर्वसम्पत्प्रवर्धनम् पुत्रप्रथमपुत्राणां पुरुषार्थप्रदायकम् इदं विशेषात् श्रीदेव्याः स्तोत्रं प्रीतिविधायकम् जपे नित्यं प्रयत्नेन ललितोपासि तत्परः प्रातः स्नात्वा विधानेन सन्ध्या कर्म समाप्य च पूजा गृहं ततो गत्वा चक्रराजं समर्चयेत् विद्यां जपेत् सहस्रं वा द्विशतं शतमेव वा रहस्यनाम साहस्रम् इदं पश्चात् पठे नरः जन्म मध्ये स पृच्छापि यये तत्पठते सुधीः तस्य पुण्यफलं वक्ष्ये शृणुत्वं कुम्भसम्भव गङ्गादि सर्वतीर्थेषु यस्नायात् कोटिजन्मसु कोटिलिङ्गप्रतिष्ठां च यः कुर्यादविमुक्तये कुरुक्षेत्रे च यो दद्यात् कोटिवारं रविग्रहे कोटिसुवर्णभाराणां श्रोत्रियेषु द्विजन्मसु यः कोटिं हयमेधानाम् आहरेद्गाङ्गरोधसी आचरेतूपकोटिर्यो निर्जरे मरुभूतले दुर्भिक्षे यः प्रतिदिनं कोटिब्राह्मणभोजनम् श्रद्धया परया कुर्यात् सहस्रं परिवत्सरान् तत्पुण्यं कोटिगुणितं भवेत् पुण्यमनुत्तमम् रहस्यनाम साहस्रे नाम्नोऽप्येकस्य कीर्तनात् रहस्यनाम साहस्रे नामैकमपि यः पठेत् तस्य पापानि नश्यन्ति महान्त्यपि न संशयः नित्यकर्मानुष्ठानात् निषिद्धकरणादपि यत्पापं जायते पुंसां तत्सर्वं नश्यति ध्रुवम् बहुनात्र किमुक्तेन शृणुत्वं कुम्भसम्भव अत्रैकनाम्नो या शक्तिः पातकानां निवर्तने तन्निवर्त्यमहं कर्तुं नालं लोकश्चतुर्दश यस्त्यक्त्वा नाम साहस्रं पापहानिमभीप्सति सहि शीतनिवृत्तर्थं हिमशैलं निषेवते भक्तो यकीर्तये नित्यम् इदं नाम सहस्रकम् तस्मै श्रीललिता देवी प्रीताभीष्टं प्रयच्छति अकीर्तयन्निदं स्तोत्रं कथं भक्तो भविष्यति नित्यं सङ्कीर्तनाशक्तः कीर्तयेत् पुण्यवासरे सङ्क्रान्तौ विषवे चैव स्वजन्मत्वितये यने नवम्यां वा चतुर्दश्यां सितायां शुक्रवासरे कीर्तये नाम साहस्रं पौर्णमास्यां विशेषतः पौर्णमास्यां चन्द्रबिम्बे ध्यात्वा श्रीललिताम्बिकां पञ्चोपचारैः सम्पूज्य पठे नाम सहस्रकम् सर्वे रोगाः प्रणश्यन्ति दीर्घायुष्यञ्च विन्दति अयम् आयुष्करो नाम प्रयोगः कल्पचोदितः ज्वरातिं शिरसि स्पृष्ट्वा पठे नाम सहस्रकम् तत्क्षणात् प्रशमं याति शिरस्थोदो ज्वरोऽपि च सर्वव्याधिनिवृत्त्यर्थं स्पृष्ट्वा भस्मजपेदिदम् तद्भस्मधारणादेव नश्यन्ति व्याधयक्षणात् जलं सम्मन्त्य कुम्भस्थं नाम साहस्रतो मुने अभिषिञ्चे ग्रहग्रस्तान् ग्रहा नश्यन्ति तत्क्षणात् सुधासागरमध्यस्थां ध्वात्वा श्रीललिताम्बिकां यः पठे नाम साहस्रं विषं तस्य विनश्यति वन्ध्यानां पुत्रलाभाय नाम सहस्रमन्त्रितम् नवनीतं प्रदद्यातु पुत्रलाभं भवेत् ध्रुवम् देव्या पाशेन सम्बद्धाम् आकृष्णामङ्कुशेन च झाकाभीष्टं स्त्रियं रात्रौ जपे नाम सहस्रकम् आयाति स्वसमीपं सा यज्जप्यन्तः पुरङ्गता राजाकर्षणकामश्चे राजा वसतदिङ्मुखः त्रिरात्रं यः पठेदेतत् श्रीदेवी ध्यानतत्परः स राजा पारवस्येन तुरङ्गं वामतङ्गजम् आरुह्यायाति निकटं दासवत् प्रणिपत्य च तस्मै राज्यं च कोशं च ददात्येव वशं गतः
रहस्य नाम सहस्रं यः कीर्तयति नित्यशः तन्मुखालोकमात्रेण मुख्ये लोकत्रयं मुने यस्विदं नाम सहस्रं सकृत् पठति भक्तिमान् तस्य ये शत्रवस्तेषां निहन्ति शरभेश्वरः योगाभिचारं कुरुते नाम सहस्रपाठके निर्वर्त्य तत्क्रियां हन्यात् तं वै प्रत्यङ्गिरा स्वयं ये क्रूरदृष्ट्या वीक्षन्ते नाम सहस्रपाठकम् तासन्धान् कुरुते क्षिप्रं स्वयं मार्ताण्डभैरवः धनं यो हरते चोरो नाम सहस्रजापिनः यत्र यत्र स्थितं वापि क्षेत्रपालो निहन्ति तं विद्यासु कुरुते वादं यो विद्वान् नाम जापिनः तस्य वाक्सम्वनं सद्यः करोति न कुलेश्वरी यो राजा कुरुते वैरं नाम सहस्रजापिनः चतुरङ्गबलं तस्य दण्डिनी संहरे स्वयं यः पठे नाम सहस्रं षण्मासं भक्तिसंयुतः लक्ष्मीश्चाञ्चल्यरहिता सदा तिष्ठति तद्गृहे मासमेकं प्रतिदिनं त्रिवारं यः पठे नरः भारती तस्य जिह्वाग्ररङ्गे नृत्यति नित्यशः यस्वैकवारं पठति पक्षमात्रमतं जितः मुह्यन्ति कामवशका मृग्याक्षस्तस्य वीक्षणात् यः पठे नाम सहस्रं जन्म मध्ये सकृन्नरः तद्दृष्टिगोचरास्तद्वे मुच्यन्ते सर्वकिल्बिषैः यो वेति नाम सहस्रं तस्मै देयं द्विजन्मने अन्नं वस्त्रं धनं धान्यं नान्येभ्यस्तु कदाचन श्रीमन्त्रराजं यो वेत्ति श्रीचक्रं यः समर्चति यः कीर्तयति नामानि तं सत्पात्रं विदुर्बुधाः तस्मै देयं प्रयत्नेन श्रीदेवी प्रियमिच्छता न कीर्तयति नामानि मन्त्रराजं न वेत्ति यः पशुतुल्यस्य विज्ञेयः तस्मै दत्तं निरर्धकम् परीक्ष विद्या विदुषस्तेभ्यो दद्याद्विचक्षणः श्रीमन्त्रराजसदृशो यथा मन्त्रो न विद्यते देवता ललिता तुल्या यथा नास्ति घटोद्भवा रहस्य नाम सहस्रतुल्या नास्ति तथा स्तुतिः लिखित्वा पुस्तके यस्तु नाम सहस्रमुत्तमम् समर्चयेत् सदा भक्त्या तस्य तुष्यति सुन्दरी बहुनात्र विमुक्तेन शृणुत्वं पुंवसम्भवा नानेन सदृशं स्तोत्रं सर्वतन्त्रेषु विद्यते तस्मादुपासको नित्यं कीर्तयेदिदमादरात् येभिर्नाम सहस्रैस्तु श्रीचक्रं योचयेत् सकृत् पद्मैर्वा तुलसीपत्रैः कल्हारैर्वा कदम्बकैः चम्पकैर्जातिकुसुमैः मल्लिकाकरवीरकैः उत्पलैर्बिल्वपत्रैर्वा कुन्दकेसरपाटलैः अन्यै सुगन्धिकुसुमैः केतकी माधवीमुखैः तस्य पुण्यफलं वक्तुं न शक्नोति महेश्वरः तावेत ललिता देवी स्वचक्रार्जनजं फलम् अन्ये कथं विजानीयुः ब्रह्माद्या स्वल्पमेधसः प्रतिमासं पौर्णमास्यां येभिर्नाम सहस्रकैः रात्रौ यश्चक्रराजस्ताम् अर्चयेत् परदेवताम् स एव ललिता रूपः सद्रूपा ललिता स्वयं न तयोर्विद्यते भेदो भेदकृत्वा प्रकृद्भवेत् महानवम्यायो भक्तः श्रीदेवीं चक्रमध्यगाम् अर्चये नाम सहस्रैः तस्य मुक्तिः करे स्थिता यस्तु नाम सहस्रेण शुक्रवारे समर्चयेत् चक्रराजे महादेवीं तस्य पुण्यफलं शृणु सर्वान् कामानवाप्नोति सर्वसौभाग्यसंयुतः पुत्रपौत्रादिसंयुक्तो भुक्त्वा भोगान्यदीक्षितान् अन्ते श्रीललिता देव्या सायुज्यमतिदुर्लभम् प्रार्थनीयं शिवाद्यैश्च प्राप्नोत्येव न संशयः यः सहस्रं ब्राह्मणानां येभिर्नाम सहस्रकैः समर्च्य भोजयेद्भक्त्या पायसापोपषड्रसैः तस्मै प्रीणाति ललिता स्वसाम्राज्यं प्रयच्छति न तस्य दुर्लभं वस्तु त्रिषु लोकेषु विद्यते निष्कामः कीर्तयेद्यस्तु नाम सहस्रमुत्तमम् ब्रह्मज्ञानमवाप्नोति येन मुच्येत बन्धनात् धनाद्धि धनमाप्नोति यशोद्धि चाप्नुयाद्यशः विद्याद्धि चाप्नुयाद् विद्यां नाम सहस्रकीर्तनात् न
अनेन सदृशं स्तोत्रं भोगमोक्षं प्रदं मुने कीर्तनीयमिदं तस्माद् भोगमोक्षादिभिर्नरैः चतुराश्रयनिष्ठैश्च कीर्तनीयमिदं सदा स्वधर्मसमनुष्ठानवैकल्यपरिपूर्तये कलौ पापैकबहुले धर्मानुष्ठानवर्जिते नाम संकीर्तनं मुक्त्वा नृणानान्यत्परायणम् लौकिकाद्वचनान् मुख्यं विष्णुनामानुकीर्तनम् विष्णुनाम सहस्राच्च शिवनामैकमुत्तमम् शिवनाम सहस्राच्च देव्या नामैकमुत्तमम् देवी नाम सहस्राणि कोटिशः सन्ति कुम्भजा तेषु मुख्यं दशविधं नाम सहस्रमुच्यते गंगा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दश गंगा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दश गंगा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दश रहस्य नाम सहस्रं मुख्यं दशसुतेष्वती तस्मात् संकीर्तये नित्यं कलिदोषनिवृत्तये मुख्यं श्रीमातृनामेति न जानन्ति विमोहिताः विष्णुनाम परा केचित् शिवनाम परा परे न कश्चिदपि लोकेषु ललिता नाम तत्परः येनान्यदेवता नाम कीर्तितं जन्मकोटिषु तस्यैव भवति श्रद्धा श्रीदेवी नाम कीर्तने चरमे जन्मनि यथा श्रीविद्योपासको भवेत् नाम सहस्रपाठश्च तथा चरम जन्मनि यथैव विरला लोके श्रीविद्याचारवेदिनः तथैव विरला लोके नाम सहस्रपाठकाः मन्त्रराजजपश्चैव चक्रराजार्चनं तथा रहस्य नाम पाठश्च नाल्पस्य तपसः फलम् अपठन्नाम सहस्रं प्रीणयेद्यो महेश्वरीम् स चक्षुषा विना रूपं पश्येदेव विमूढधीः रहस्य नाम सहस्रं चत्वार सिद्धिकामुकः स भोजनं विना नूनं शून्यवृत्तिमभीप्सति यो भक्तो ललिता देव्या सन्नित्यं कीर्तयेदिदं नान्यथा प्रीयते देवी कल्पकोटिशतैरपि तस्माद् रहस्य नामानि श्रीमातुः प्रियतः पठेत् इति ते कथितं स्तोत्रं रहस्यं कुम्भसम्भवा नाविद्यावेदिने ब्रूयात् नाभक्ताय कदाचन यथैव गोप्या श्रीविद्या तथा गोप्यमिदं मुने पशुतुल्येषु न ब्रूयात् जनेषु स्तोत्रमुत्तमम् यो ददाति विमूढात्मा श्रीविद्यारहिताय च तस्मै कुप्यन्ति योगिन्यो सोऽनद्धं सुमहास्मृतः रहस्य नाम सहस्रं तस्मात् सङ्गोपयेदिदम् स्वातन्त्र्येण मया नोक्तं तवापि कलशोद्भवा ललिता प्रेरणेनैव मयोक्तं स्तोत्रमुत्तमम् कीर्तनीयमिदं भक्त्या कुम्भयोनि निरन्तरम् तेन तुष्टा महादेवी तवाभीष्टं प्रदास्यति इत्युक्त्वा श्रीहयग्रीव ज्ञात्वा श्रीललिताम्बिकाम् आनन्दमग्नहृदयः सज्जः पुलकितो भवतु श्रीब्रह्मपुराणे उत्तरखण्डे हयग्रीवपदस्य संवादे श्रीललितारहस्यनाम सहस्रफलनिरूपणं नाम तृतीयोऽध्यायः समाप्तः।